ॐ मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तस्त्रीलिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र तृतीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् तृतीये पाठे वयं विभाषा दिक्समासे बहुव्रीहौ इति सूत्रस्थं प्रत्युदाहरणविचारं कृतवन्तः। तत्र उक्तं यत् नाम दिङ्नामान्यन्तराले इति प्रतिपदोक्तस्य दिक्समासस्य ग्रहणम् एव अत्र विकल्पेन सर्वनामसंज्ञायां कर्तव्यायां भवति। तत्र अनेकमन्यपदार्थे इत्यनेन विधीयते यत्र बहुव्रीहिः। तत्र तु विभाषादिक्समासे बहुव्रीहौ इति विकल्पेन सर्वनामसंज्ञा न भवति। तत्र उक्तं या उत्तरा सा पूर्वा अस्याः उन्मुक्तायाः तस्यै उत्तरपूर्वायै। अत्र अनेकमन्यपदार्थे इत्यनेन बहुव्रीहिः भवति इति कृत्वा सर्वनामसंज्ञा निषिध्यते, न बहुव्रीहौ। तत्र नाम दिङ्नामान्यन्तराले इत्यनेन समासः नास्ति इति कृत्वा अत्र नाम सर्वनामसंज्ञायाः विकल्पः न भवति इति अस्माभिः पठितं। पुनश्च तत्र विभाषादिक्समासे इति एतावता एव सिद्धे बहुव्रीहिग्रहणम् अत्र स्पष्टतार्थम् अस्ति इति अपि तत्र उक्तम्। ततः अन्तरस्यै शालायै इति उदाहरणान्तरं तत्र साधितं सर्वनामसंज्ञकस्य शब्दस्य तस्य बाह्यायै इति अर्थः भवति इत्यपि दृष्टं। ततश्च अपुरीति वक्तव्यम् इति यद्वार्तिकं पूर्वं पठितं तस्य अपि अत्र स्मरणं कृतं। तेन अन्तरायै नगर्यै इति तत्र पूः अर्थे यत्र अन्तरशब्दः प्रयुज्यते तत्र अपि सर्वनामसंज्ञायाः निषेधः भवति। अतः अन्तरायै इत्यत्र सर्वनामसंज्ञाश्रितः स्याट् न भवति, अपि तु याडागमः इत्यनेन याडेव भवति इति च तत्र पठितं। तदनन्तरं विभाषा द्वितीया तृतीयाभ्याम् इति सूत्रं पठितं। तस्य अर्थः दृष्टः यत् द्वितीया तृतीया इति आभ्यां शब्दाभ्यां परतः ङितः स्याट् आगमः भवति, अपि च आप् यः भवति तस्य ह्रस्वः भवति। तत्र ग्रन्थकारेण उक्तं यत् इदं सूत्रं त्यक्तुं शक्यं। कुतः? तीयस्य ङित्सूपसङ्ख्यानात् इति, तीयान्ताः ङित्सु पठ्यन्ते इति कृत्वा विभाषाप्रकरणे तीयस्य ङित्सूपसङ्ख्यानम् इति पूर्वं पठितं यद्वार्तिकं तदनुसारम् इति भावः। समीचीनं। ततः तत्र द्वितीयस्यै द्वितीयायै द्वितीयस्याः द्वितीयायाः द्वितीयस्याः द्वितीयायाः द्वितीयस्यां द्वितीयायाम् इत्यादीनि रूपाणि साधितानि। अन्यानि रूपाणि तु रमाशब्दवदेव भवन्ति इति च तत्र दृष्टं। तदनन्तरं तत्र अम्बार्थाः केचन शब्दाः तेषां
ह्रस्वविधानम् अम्बार्थनद्योर्ह्रस्वः इत्यनेन सूत्रेण स्मारितम्। हे अम्बा, हे अक्का, हे अल्ला इति। ततश्च भाष्ये पठितवार्तिकद्वयं पुरस्कृत्य तत्र यः अपेक्षितः अर्थः, अपेक्षितः सिद्धान्तः, तद्विषये वार्तिकेन एकेन उक्तम्। असंयुक्ताः ये डलकाः तदवतां ह्रस्वः न भवति इति। यथा अम्बाडा, अम्बाला, अम्बिका एते शब्दाः अपि अम्बार्थाः एव वर्तन्ते, परन्तु एतेषु शब्देषु क्रमशः डवर्णः, लवर्णः, कवर्णश्च असंयुक्तः वर्तते, संयुक्तः नास्ति। असंयुक्तः वर्तते इति कृत्वा तेषां ह्रस्वः न भवति। अतः सम्बुद्धौ च इत्यनेन एत्वमेव तत्र भवति। हे अम्बाडे, हे अम्बाले, हे अम्बिके इति इमानि उदाहरणानि तत्र दृष्टानि। तदनन्तरं जराशब्दे कश्चन विशेषः वक्तुम् आरब्धः। जराशब्दः जरुषवयोहानौ इत्यनेन इत्यस्माद्धातोः षिद्विधादिभ्यो ङि इत्यनेन अङि सति ऋदृशोङि गुणः इत्यनेन गुणेरपरत्वे च सति अदन्तत्वात् टापि तत्र सिद्ध्यति। ततः सुप्रत्ययः भवति, तस्य हल्ङ्यादिना लोपः भवति, जरा इति रूपं सिद्धं भवति। तत्र द्विवचने तु जरस् जरा इत्यस्मात् औ इति विभक्तिः परतः भवति, अर्थात् अजादिः विभक्तिः सा। अतः जरायाः जरसन्न्यतरस्याम् इत्यनेन विकल्पेन तत्र अजादिविभक्तौ परतः जरस् इति आदेशः भवति। अतः जरस् औ, जरसौ इति रूपं तत्र भवति। तत्र मूले उक्तं यत् शीभावात् परत्वात् जरस् इति। नाम प्रकृते आदौ वयम् औङ् आपः इत्यनेन जराशब्दात् औङः नाम औ इत्यस्य स्थाने शी इति आदेशं कुर्मः, तस्य च इ इति अवशेषयामः, तदनन्तरं जरसादेशं कुर्मः, ततः जरस इ इत्यवस्थायां जरसी इति रूपं साधयामः इति यदस्ति तथा न भवति। अत्र वस्तुतः शीभावं प्रबाध्य परत्वात् आदौ जरस् प्रवर्तते। कृते तु जरसी आबन्तत्वं न भवति, तदा तु सकारान्तत्वं वर्तते जरसशब्दस्य। अतः कृत्वा ततः परतः विद्यमानस्य औ इत्यस्य शी अपि न भवति, जरसौ इत्येव रूपं भवति इति अस्माभिः गतपाठे पठितम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्। ननु शीभावे कृते सति आवन्तसन्निपातम् उपजीव्य प्रवृत्तस्य तस्य सन्निपातपरिभाषया आवन्तत्वविघातक जरसादेशनिमित्तत्वासम्भवेन जरसादेशाभावे आदगुणे जरे इत्येव स्यादित्यत आह शीभावादिति। जरसि कृते तु आवभावान् शीभावः इति भावः। तस्मात् तत्र जरसौ इत्येव रूपं द्विवचने जरसादेशपक्षे भवति। जरसादेशाभावपक्षे तु जरे इत्येव रूपं भवति, रमाशब्दवदेव, रमे इति वदेव भवति इति चापि अस्माभिः गतपाठे स्पष्टीकृतम्। एवञ्च एतावान् विषयः अस्माभिः तत्र गतपाठे पठितः। अयञ्च अजन्तस्त्रीलिङ्गप्रकरणस्य तृतीयः पाठः सम्पन्नः। अधुना तावत् अजन्तस्त्रीलिङ्गप्रकरणस्य तत्र चतुर्थः पाठः आरब्धः भवति। समीचीनम्। इदानीं वयं
अग्रे पश्यामः। अस्माभिः तत्र दृष्टं यत् वयं जरा इति शब्दस्य द्वितीयाविभक्तेः प्रथमाविभक्तेः एकवचनस्य रूपं अपि च द्विवचनस्य रूपद्वयं साधितवन्तः। समीचीनं। व्याख्याता तत्र कथयति जरसः अर्थात् बहुवचने जस् प्रत्ययः भवति, तस्य अस् इति अवशिष्यते, तस्य च तत्र असः नाम अजादित्वं वर्तते, अतः कृत्वा जराशब्दस्य स्थाने जरस् इति आदेशः भवति। जरा जरस् अस् जरसः इति रूपं सिद्धं भवति। पक्षे तु यस्मिन् पक्षे जरसादेशः न भवति तत्र तु जरसः इत्येव भवति। तदनन्तरं तत्र द्वितीयाविभक्तेः एकवचनस्य रूपं दत्तं जरसम्। आं प्रथमविभक्तेः बहुवचने जरसादेशपक्षे जराः इति रूपम् इति उक्तमेव। आं द्वितीयाविभक्तेः एकवचने जरसादेशपक्षे जरस जरसं, जरसादेशाभावपक्षे जरां रमाम् इतिवत्। समीचीनं। द्विवचने जरसौ, यथा प्रथमाद्विवचने तद्वदत्रापि जरसौ पक्षे जरे। समीचीनं। बहुवचने तत्र जरसः शस् भवति, तस्य अस् अवशिष्यते, जरसः इति रूपं भवति। पक्षे अर्थात् जरसादेशाभावपक्षे अपि जरसः इत्येव रूपं भवति। तृतीयाविभक्तेः एकवचनस्य रूपं दर्शयति व्याख्याता जरसा, यतः अजादिविभक्तिः परतः वर्तते, अतः जरसा। ततः जरसादेशाभावपक्षे जरया इति रूपं भवति। तत्र कञ्चन विशेषं कथयति। न च अत्र जरा आ इति स्थिते जरसादेशं बाधित्वा परत्वात् आङिचापः इति एत्वे। एवं खलु जरायाः जरसन्यदर्स्याम् इति तत्र ह्रस्वनद्यापो नुटु इति पूर्वं क्षन्तव्यः, आङिचापः इति पूर्वं प्रवर्तेत। यतोहि जरसादेशविधायकं शास्त्रं सप्तमाध्यायस्य प्रथमपादस्य 1,100तमं भवति। समीचीनम्। आङिचापः इति तु तृतीये पादे भवति, नाम सप्तमाध्यायस्य तृतीयपादस्य 5,100तमं सूत्रं भवति। अतः आङिचापः इति एत्वविधायकं यत् सूत्रं वर्तते तत् परत्वं भजते। अतः तत्र कथयति, नाम प्रकृतेपि जरा आ इत्यवस्थायां जरसादेशं बाधित्वा परत्वात् आङिचापः इत्यनेन आदौ एत्वं भवेत्। जरा ए आ कथयति अयादेशे, नाम ए इत्यस्य स्थाने अयादेशे जरया इत्येव युक्तमिति वाच्यं, नाम जरया इत्येव प्रयोगः भवति। समीचीनं। कथयति नाम एवं न वक्तव्यं, नाम जरसा इति न भवति, जरया इत्येव भवति इति न वक्तव्यं। कुतः? एकदेशविकृतन्यायेन कृतेपि एत्वे, नाम एत्वं कृतं चेदपि तस्य एकदेशः एव विकृतः भवति खलु। एकदेशविकृतम् अनन्यवत्, तद् अन्यवत् नास्ति, जरावदेव अस्ति इति भावः। एवं खलु। कृतेपि एत्वे प्रवृत्तस्य जरसादेशस्य नित्यतया तस्यैव प्रवृत्तेः, नाम एत्वं क्रियते चेदपि न क्रियते चेदपि जरसादेशः प्रवर्तते एव, सः नित्यः। एकदेशविकृतमनन्यवत् इति न्यायं पुरस्कृत्य एत्वात् परमपि जरसादेशस्य प्रवृत्तिः भवितुम् अर्हति। अतः कृतेपि एत्वे अकृतेपि एत्वे जरसादेशः प्राप्नोति एव इति कृत्वा कृताकृतप्रसङ्गीयः विधिः सः नित्यः इति न्यायेन
जरसादेशस्तु भवत्येव। कुतः कथयति? परान्नित्यस्य बलवत्वात्। परशास्त्रापेक्षयापि नित्यशास्त्रस्य बलवत्वं भवति इति परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति परिभाषापठनवेलायाम् अस्माभिः सोदाहरणं पठितम्। अतः प्रकृते अष्टाध्याय्यां पूर्वस्य जरसादेशविधायकस्य शास्त्रस्य नित्यत्वात् प्रवृत्तिः अत्र भवत्येव। समीचीनं। कथयति? कृते तु जरसि आवभावात् एत्वन्न। यदि तु जरसादेशः प्रवृत्तः तर्हि तु आवन्तत्वं नाम तत्र आवेव न भवति, तत्र सकारः अन्ते लभ्यते, आवेव न भवति इति कृत्वा एत्वमपि तत्र न भवति। समीचीनं। द्विवचने अजादिः विभक्तिः परतः नास्ति, अतः एकमेव रूपं भवति, नाम जरसादेशः न भवति, अतः एकमेव रूपं भवति जराभ्यां। बहुवचने तत्र जराभिः इत्येव रूपं भवति। ङे कथयति? नाम ङे इति प्रत्यये परतः जरसे। समीचीनं। तत्र जरस् नाम जरा इत्यस्मात् शब्दात् ङे इति प्रत्ययः तस्य ए इति भवति। जरसे इति रूपं सिद्धं भवति। जरसादेशाभावपक्षे तु जरायै इति रूपं भवति। तृतीया विभक्तेः एकवचने तत्र विकल्पेन नाम जरसादेशाभावपक्षे तत्रापि जरया इति रूपं भवति। ततः अग्रे कथयति? न च अत्र नाम चतुर्थी विभक्तेः एकवचनसन्दर्भे कथयति। न च अत्र जरा ए इति स्थिते जरसादेशं बाधित्वा परत्वात् याटि। एवं खलु? याडापः इति परत्वं भजते खलु? सप्तमाध्यायस्य तृतीयपादस्य 13-शततमं सूत्रं भवति। किं? याडापः। जरसादेशविधायकं तु अधुनैव उक्तं प्रथमे पादे भवति इति। तदेव कथयति। जरसादेशं बाधित्वा परत्वात् याटि वृद्धौ जरायै इत्येव युक्तमिति वाच्यं। तथा न भवति। कुतः कथयति? अन्तरङ्गत्वेन जरसादेशस्यैव प्रवृत्तेः परात् अन्तरङ्गस्य बलवत्वात्। एवं खलु? नाम जरसादेशविधायकं शास्त्रं जरायाः जरसन्यतरस्याम् इति याडापः इति सूत्रापेक्षया अन्तरङ्गत्वं भजते अल्पापेक्षत्वात्। याडापः इति तु बह्वपेक्षत्वात् बहिरङ्गत्वं भजते। अतः अल्पापेक्षत्वात् तत्र परशास्त्रमपि प्रबाध्य अन्तरङ्गशास्त्रं जरायाः जरसन्यतरस्याम् इत्येव प्रवर्तते इति भावः। तस्मात् जरसे इति रूपं सिद्धं भवति। तदेव कथयति। अन्तरङ्गत्वं कथं भवति तदा अग्रे कथयन् अस्ति। कथयति आपः परस्य ङितः सुपः विहितस्य याटः बह्वाश्रयत्वेन बहिरङ्गत्वात्। नाम आवन्तमङ्गमपेक्षितं, ततः परतः ङित् अपेक्षितः, सः ङित् सुप् भवेत्। तादृशस्य याडागमः भवति। एतावन्ति निमित्तानि अत्र अपेक्षितानि। जरायाः जरसन्यतरस्याम् इति तथा नास्ति। जराशब्दः अस्ति, तत् परतः अजादिविभक्तिः अस्ति चेत् पर्याप्तम्। अतः तस्य अन्तरङ्गत्वं वर्तते अल्पापेक्षत्वात्। अतः याडागमः बहिरङ्गः अत्र न प्रवर्तते। असिद्धं बहिरङ्गमन्तरङ्गे अथवा परापेक्षयापि अन्तरङ्गस्य बलीयस्त्वं भवति इति अस्माभिः पूर्वं पठितम्। समीचीनं। चतुर्थी विभक्तेः द्विवचने तत्र जराभ्याम् इति रूपं, बहुवचने भ्यसि सति जराभ्यः इति च रूपं भवति। समीचीनं। ततः कथयति ङसि ङसोः जरसः नाम ङस् प्रत्ययः
पूर्वद् प्रथमतया भवति, तस्य अस् अवशिष्यते। षष्ठी एकवचने अपि ङस् इत्यस्य अस् अवशिष्यते। जरा अस् इति स्थितिः भवति। तत्र कथयति अत्रापि पूर्ववद्याट्न। पूर्ववत् नाम अधुनैव यदुक्तं, नाम याडापः इति बहिरङ्गं भवति। अतः अन्तरङ्गत्वात् तत्र जरसादेश एव प्रवर्तते। अतः जरस् अस् जरसस् उभयत्रापि जरसः इति रूपं भवति। पञ्चमी विभक्तेः द्विवचने जराभ्याम् इत्येव भवति। अजादिविभक्तिः नास्ति सा इति कृत्वा तत्र जरसादेशः न भवति। बहुवचने जराभ्यः। षष्ठी द्विवचनस्य रूपं कथयति व्याख्याता जरसोः। एवं खलु। तत्र जराशब्दात् ओस् प्रत्ययः परतः भवति। तत्र कथयति, नाम ओस् इति च अजादिविभक्तिः भवति। अतः कथयति एत्वं बाधित्वा नित्यत्वात् जरस्। यथा तृतीयाविभक्तेः एकवचनविचारः कृतः खलु, तद्वत् आङ्जापः इत्यनेन एत्वं कृतं चेदपि एकदेशविवृतन्यायं पुरस्कृत्य जरसादेशः प्रवर्तते एव। अतः कृताकृतप्रसङ्गित्वात् जरसादेशः नित्यः। अतः कृते तु जरसादेशे तस्य आवन्तत्वाभावात् एत्वं न सम्भवति। समीचीनम्। अतः नित्यत्वात् जरस् इत्युक्तं। तर्हि जरस ओस् जरसोस् सस्य ऋत्वे विसर्गे सति जरसोः इति रूपं भवति। पक्षे रमाशब्दवत् एत्वे सति जरयोः इति रूपं भवति। आमि कथयति, नाम षष्ठीविभक्तेः बहुवचने आम् इति प्रत्ययः भवति। तत्र जरसाम् इति रूपं भवति। तत्र कथयति, नाम जराशब्दः भवति, आम् परतः भवति। तत्र जरसादेशे सति जरस आम् जरसाम् इति रूपं सिद्धं भवति। तत्र व्याख्याता कथयति ननु आमि नुटि कृते, आम् परतः यदा भवति तदा तत्र नुट् यदि क्रियते अजादिविभक्त्यभावात् कथं जरसादेशः, नाम नुट् यदि प्रवृत्तः तर्हि अजादिविभक्तिपरकत्वं न भवति खलु। या जरायाः जरसन्यजरस्याम् इत्यस्य कृते अपेक्षिता भवति। आम्, नुट् आमः एव अवयवः, सत्यम् अङ्गीकुर्मः, परन्तु नुटि सति अजादित्वम् आमः व्याहतम्, अर्थात् अपगतम्। समीचीनं। तर्हि तत्र कथयति कथं जरसादेशः, तथा चेत् जरसादेशः अत्र कथं प्रवर्तते इत्यतः आह किमाह आमिनुटः इति मूले पश्यन्तु। तत्र उक्तम् आमिनुटः परत्वात् जरस्। एवं ह्रस्वनद्यापोनुट् सप्तमाध्यायस्य प्रथमपादस्य 54 सूत्रं भवति। जरसादेशः नाम जरसादेशविधायकं सूत्रं तस्मिन्नेव पादे 1,100तमं सूत्रं भवति। अतः आमि परतः नुटं प्रबाध्य परत्वात् जरस् आदौ भवति। सम्यक्। कृते तु जरसि नुट् न सम्भवति आवन्तत्वाभावात्, अथवा ह्रस्वनद्यापो नुट् इति सूत्रस्य निमित्ताभावात्। समीचीनम्। अतः तत्र जरसादेशः एव भवति। अतः जरस् आम् जरसाम् इति रूपं सिद्धं भवति। जरसादेशाभावपक्षे तु जराणाम् इति रमाणाम् इति वत् रूपं भवति इति भावः। समीचीनम्। सप्तमीविभक्तेः एकवचने कथयति व्याख्याता ङौ जरसि। एवं खलु। तत्र जरा ङि इत्यवस्थायां जरसादेशः भवति। जरस् इ जरसि इति रूपं सिद्धं भवति। तत्र कथयति परमपि ङेरामं याटं च
नित्यत्वात् अन्तरङ्गत्वात् च क्रमेण बाधित्वा जरस् इति। नाम ज्ञेनां नद्यां नीभ्यः जरसादेशापेक्षया अष्टाध्याय्यां परत्वं भजते। षोडशोत्तरशततमं सूत्रं भवति सप्तमाध्यायस्य तृतीयपादस्य किं ज्ञेनां नद्यां नीभ्यः इति। अतः तत्सूत्रं परतः विद्यमानम् अपि तत्र नित्यत्वात् प्रवर्तते। किं जरसादेशः यथा ज्ञेरां नद्यां नीभ्यः इत्यनेन ज्ञेः स्थाने आं कृतः न कृतः चेदपि जरसादेशः प्रवर्तते। यथा ङी या विभक्तिः वर्तते सापि अजादिः वर्तते, तस्याः स्थाने आमादेशः कृतः चेत् स्थानिवद्भावेन तस्मिन् ङित्वे सति तस्याः आमादेशस्यापि अजादित्वम् अस्ति एव। अतः कृते अकृते च आमादेशे जरस् प्रवर्तते एव नित्यत्वात्। कृते तु जरसि आं न सम्भवति। एवं खलु यथा आबन्तात् परतः अपेक्षितः ङि ज्ञेनां नद्यां नीभ्यः इत्यस्मै सूत्राय। समीचीनम्। अपि च याटञ्च नित्यत्वात् याटञ्च अन्तरङ्गत्वात् क्रमेण इत्युक्तं खलु। याट् तु अन्तरङ्गत्वात् बाध्यते। नाम याडापः इत्यनेन याडपि तत्र न सम्भवति। यथा चतुर्थ्यादौ अस्माभिः दृष्टं तत्रापि याट् अन्तरङ्गत्वात् जरसादेशेन एव बाध्यते। अतः तत्र जरसादेश एव भवति। जरस् ङि ङि इत्यस्य इ अवशिष्यते, जरसि इति रूपं सिद्धं भवति। समीचीनं। पक्षे जरे इति रूपं भवति। द्विवचने जरसोः जरयोः इति रूपद्वयं पूर्ववदेव। बहुवचने हलादिविभक्तिः परतः वर्तते, अजादिः नास्ति, अतः एकमेव रूपं जरासु इति। सम्यक्। सम्बोधने हे जरे, हे जरसौ, हे जरे, हे जरसः, हे जराः इत्येवं रीत्या रूपाणि भवन्ति। अग्रे कथयति पक्षे हलादौ च रमावत् इति। इमानि च सर्वाणि रूपाणि अनुपदम् उक्तानि एव। नाम पक्षे नाम यस्मिन् पक्षे जरसादेशः न भवति, हलादौ च नाम हलादिः विभक्तिः परतः यदा भवति भ्याम् इत्यादिः, तदा रमावत् तदा रमा शब्दवत् एव रूपाणि अत्र भवन्ति इति भावः। अग्रे उक्तवान् जरसादेशाभावपक्षे हलादावपि नाम जरसादेशाभावपक्षे एव इति न, हलादावपि रमावदित्यर्थः। नाम रमा इति रूपवत् अत्रापि रूपं भवति इति भावः। मूले यदुक्तं पक्षे हलादौ च रमावत् इति। समीचीनम्। इति आदौ सर्वाणि रूपाणि अत्र साधितानि। एकवारं तत्र जरसादेशपक्षे जरसादेशाभावपक्षे कानि कानि रूपाणि भवन्ति, क्व क्व विशेषः भवति इति तत्र मूले उक्तं। व्याख्यात्रा तु सूक्ष्मतया सर्वमपि उक्तम्। अधुना अत्र अग्रे वर्तते कश्चन विषयः विशिष्टः। व्याख्याता कथयति पश्यन्तु। मतान्तरं दूषयितुम् अनुवदति इति। नाम अत्र जरसादेशपक्षे केषाञ्चन भिन्नं मतं वर्तते, अतः तद्दूषयितुं तस्य दूषणं कर्तुम् अनुवदति। आदौ तन्मतान्तरं किं तस्य मतान्तरम् आदौ कथयति, तदनन्तरं तस्य अग्रे दूषणं करिष्यते। नाम इदम् अयुक्तम्, इदं न युज्यते इति। किं कथयति पश्यन्तु। इह पूर्वेत्यादिना मूले पश्यन्तु। इह पूर्वविप्रतिषेधेन नाम इतः अग्रे वक्ष्यते।
कथयति। इह इह इत्यस्य अर्थं कथयति। जराशब्दे व्याख्यातारं पश्यन्तु। इह जराशब्दे जरा औ इति स्थिते शीभावम् आश्रित्य जरसी इति केचिदाहुः इत्यन्वयः। अग्रे पश्यन्तु तस्यां पङ्क्तौ। इह शी नाम जरसी इति केचिद इत्याहुः। मूले पङ्क्तिः अस्ति खलु। इह पूर्वविप्रतिषेधेन शीभावं कृत्वा सन्निपातपरिभाषया अनित्यताञ्च सन्निपातपरिभाषायाः अनित्यताञ्चाश्रित्य जरसी इति प्रयोगः भवति इति केचित् कथयन्ति इति मूले उक्तं खलु। तत्र कथम् अन्वयः कर्तव्यः, तस्यां पङ्क्तौ कथं सम्बन्धः ज्ञातव्यः इति व्याख्याता कथयन् अस्ति। इह जराशब्दे जरा औ इति स्थिते शीभावमाश्रित्य जरसी इति प्रयोगः अपि भवति। अस्माभिः तु परन्तु तथा न साधितम्। अस्माभिः तु जरसौ इत्येव रूपं तत्र साधितं। सम्यक् इति केचित् कथयन्ति। अग्रे कथयति। आश्रित्य इत्यनन्तरं नाम मूले आश्रित्य इत्युक्तं खलु। सन्निपातपरिभाषायाः अनित्यताञ्च आश्रित्य तदनन्तरं नाम तत्पदानन्तरं लिबन्तं तत्पदं तस्य पदस्य अनन्तरं जरसादेशे कृते इति शेषः। तत्र जरसादेशे कृते इत्येवं रीत्या योजयित्वा तत्र पङ्क्तिः अवगन्तव्या अथवा पङ्क्तिः वक्तव्या। समीचीनं। तर्हि पङ्क्तेः सामान्येन अर्थं पश्यामः। इह पूर्वविप्रतिषेधेन, इह नाम जराशब्दसन्दर्भे पूर्वविप्रतिषेधेन शीभावं कृत्वा नाम शीभावम् आदौ कुर्वन्ति सन्निपातपरिभाषायाः अनित्यताञ्चाश्रित्य सन्निपातपरिभाषायाः वर्तस्याः अनित्यतायाः आश्रयणं कृत्वा स्वीकृत्य वा जरसादेशे कृते इति तत्र योजनीयमिति व्याख्यात्रा उक्तं खलु। जरसादेशे कृते जरसी इति रूपं भवति इति केचिदाहुः इत्येवं केचन प्रतिपादयन्ति। परन्तु अस्माभिः तु तथा न कृतः। अस्माभिः तु तत्र मूले किमुक्तं पश्यन्तु। शीभावात् परत्वात् जरस नाम आदौ तत्र शीभावः यद्यपि प्राप्नुवन्नासीत् परन्तु तं शीभावमपि प्रबाध्य प्रकृते परत्वात् जरसेव भवति इति भावः। समीचीनं। तत्र कथयति व्याख्याता पश्यन्तु। नाम अस्याः पङ्क्तेः एव तत्र विशेषेण विस्तरेण च व्याख्यानम् अग्रे क्रियमाणं वर्तते। व्याख्यात्रा करिष्यते, परन्तु तत्र कथयन् अस्ति पूर्वं किं कथयति। ननु शीभावं बाधित्वा परत्वात् जरसादेशः एव युक्तः एवं खलु इत्यत आह। नाम जरसादेशस्य परत्वं वर्तते। तर्हि शीभावः आदौ भवतु वा जरसादेशः आदौ भवतु वा इति चेत् विप्रतिषेधे परं कार्यम् एवं किल। तर्हि परत्वात् जरसादेशः एव युक्तः यश्च अस्माभिः कृतः अपि। समीचीनम्। इत्यत आह। अतः कथयति, किं कथयति, पूर्वविप्रतिषेधेन मूले पूर्वविप्रतिषेधेन शीभावः भवति भोः इति केषाञ्चन मतं नाम अन्येषां केषाञ्चन इदं मतं भवति इति भावः। समीचीनं। कथं पूर्वविप्रतिषेधेन भवति इति चेत् कथयति अग्रे। विप्रतिषेधे परं कार्यम् इत्यत्र परशब्दस्य इष्टवाचित्ताम् आश्रित्य तत्र पर इति शब्दः पर इति शब्दस्य इष्टवाचित्वं वर्तते। नाम लक्ष्यं दृष्ट्वा पूर्वपरयोः कदाचित् परशास्त्रस्य बलीयस्त्वं भवति, लक्ष्यं दृष्ट्वैव पूर्वपरयोः पूर्वशास्त्रस्यापि बलीयस्त्वं भवति इत्येवं रीत्या अभीष्टसिद्ध्यर्थवाचकः एषः अथवा इष्टसिद्ध्यर्थवाचकः एषः परशब्दः अत्र भवति इति महाभाष्ये सिद्धान्तः प्रतिपादितः वर्तते। अयं च सिद्धान्तः अस्माभिः विप्रतिषेधे परं कार्यम् इत्यत्रापि श्रुतः, अन्यत्रापि तत्तत् प्रसङ्गानुरोधेन अस्माभिः अस्य असकृतश्रवणं कृतम् अस्य सिद्धान्तस्य। तदेव कथयति। इष्टवाचितामाश्रित्य क्वचित् पूर्वस्य प्रवृत्त्याश्रयणेन इत्यर्थः व्याख्याता कथयति। नाम क्वचित्
पूर्वस्यापि नाम उभयोः द्वयोः शास्त्रयोः अथवा सूत्रयोः तत्र पूर्वस्य शास्त्रस्यापि प्रवृत्तिः भवति, तस्यापि बलीयस्त्वं भवति इति। समीचीनम्। अतः अत्र पूर्वविप्रतिषेधम् आश्रित्य शीभावः भवितुम् अर्हति इति केचन कथयन्ति। तर्हि आदौ ते शीभावं कुर्वन्ति, तदनन्तरं जरसादेशं कुर्वन्ति। यतः शी इति आदेशे सत्यपि षकारस्य तु इति संज्ञा भवति, इ इति अवशिष्यते, तथापि तस्य अजादित्वं नापगतं, स्थानिवद्भावेन प्रत्ययत्वमपि वर्तते। अजादित्वं नापगतम् इति कृत्वा इदानीं शी इति आदेशानन्तरमपि तत्र जरसादेशः जरा इति शब्दस्य स्थाने जरायाः जरसन्यतरस्याम् इत्यनेन सूत्रेण भवितुम् अर्हति इति तत्र भावः, अभिप्रायः केषाञ्चन जनानां। समीचीनम्। अग्रे कथयति नाम इति पूर्वप्रतिषेधेन शीभावं कृत्वा नाम पङ्क्तेः एतावतः भागस्य अर्थः अस्माभिः एतावता अवगतः वर्तते। पङ्क्तेः नाम मूलपङ्क्तेः। समीचीनम्। इदानीं सन्निपातपरिभाषायाः अनित्यताञ्च आश्रित्य इति एतावतः भागस्य व्याख्यानं कर्तव्यं वर्तते। तत्र व्याख्याता अवतरणिकाम् उपनिबध्नाति, कथयति ननु आवन्तसन्निपातम् उपजीव्य प्रवृत्तस्य शीभावस्य सन्निपातपरिभाषया आवन्तसन्निपातविघातकजरसादेशनिमित्तत्वं न सम्भवति इति पूर्वपक्षः। कोऽर्थः पङ्क्तेः इति चेत् शीभावः आवन्तत्वम् आदाय उत्पन्नः। शी इत्यस्य उत्पत्तौ आवन्तशब्दः कारणं भवति। स च कः? जरा। तर्हि तम् आवन्तम् उपजीव्य अयम् उत्पन्नः, नाम तस्य कारणात् अयम् उत्पन्नः वर्तते। अतः सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य। अतः सन्निपातलक्षणः अयं विधिः, शीविधिः, शी इत्यादेशविधिः। तस्य आबन्तस्य जरा इत्यस्य अङ्गस्य जरसि इति रूपेण यः विघातः भवति, तस्य विघातस्य निमित्तं न भवति, कारणं न भवति शी इति। अतः सन्निपातपरिभाषायाः प्रवृत्त्या प्रकृते शी इति भावः कृतश्चेत् जरा इत्यस्य स्थाने जरस इति आदेशः न स्यात् सन्निपातपरिभाषाविरोधात्। परन्तु तस्यापि उपायः तैः कैश्चित् जनैः उच्यते। कः उपायः? सः अयमेव। किम् इत्यत आह किम् अग्रे उक्तं सन्निपातपरिभाषायाः अनित्यताञ्च आश्रित्य। नाम ते अत्र जरसादेशविधानार्थं सन्निपातपरिभाषायाः अनित्यतां वदन्ति। एषा परिभाषा नित्या नास्ति। इयं परिभाषा नित्या नास्ति, क्वचित् प्रवर्तते क्वचित् न प्रवर्तते। कष्टायक्रमणे इत्यादयः निर्देशाः अपि तत्र ज्ञापकाः भवन्ति। समीचीनम्। अतः अस्याः परिभाषायाः अनित्यत्वात् अत्र अप्रवृत्तिं मन्यामहे इति ते कथयन्ति। तस्याः प्रवृत्तिः न भवति, अतः कृत्वा शी इति यः वर्तते सः आबन्तस्य अङ्गस्य जरा इत्यस्य विघातकः भवितुम् अर्हति, नाम तस्य स्थाने जरस् इति आदेशं प्रापयति। अतः जरसी इति रूपं भवति। तदेव मूले उक्तम् आश्रित्य जरसादेशे कृते जरसी इति केचिदाहुः। जरसी इत्यपि रूपं भवति इति केचन कथयन्ति।
ये एवं रीत्या कथयन्ति तेषाम् इदं कथनं निर्मूलम्। अतः कथयति अग्रे तन्निर्मूलमिति मूले उक्तं तन्निर्मूलं नाम तत्तु निर्मूलं, तस्य मूलं किमपि नास्ति, नाम तत्र मानं किमपि नास्ति, प्रमाणं किमपि नास्ति। तद् व्याख्याता कथयति पूर्वविप्रतिषेधाश्रयणस्य भाष्य अपरिगणितेषु अप्रवृत्तेः। नाम पूर्वविप्रतिषेधः तत्रैव आश्रीयते यत्र भाष्ये परिगणनं कृतं वर्तते। भाष्ये पूर्वविप्रतिषेधार्थं यानि स्थलानि न परिगणितानि वर्तन्ते तत्र पूर्वविप्रतिषेधः अस्माभिः प्रवर्तयितुं न शक्यः। तथा चेत् यः कोऽपि यत्र क्वापि पूर्वविप्रतिषेधम् आदाय स्वच्छन्दतया यथापेक्षम् अनिष्टानां रूपाणामपि व्युत्पादनं कृत्वा इमानि रूपाणि साधूनि इति कथयेत्, परन्तु तथा नास्ति। तत्र इष्टवाचकत्वं यदि परशब्दस्य स्वीकर्तव्यं तर्हि तत्रैव स्वीकर्तव्यं यत्र भाष्यकारस्य अनुमतिः वर्तते अथवा यानि स्थलानि तेन परिगणितानि वर्तन्ते। भाष्यपरिगणितेषु शब्देषु अयं प्रसङ्गः नान्तर्भवति। नाम तत्र जरसी इति रूपस्य साधनाय पूर्वविप्रतिषेधः आश्रितः भवेत् इति भाष्ये तथा किमपि न दृश्यते। अग्रे च उक्तं सन्निपातपरिभाषायाः सर्वत्र अनित्यत्वाश्रयणे प्रमाणाभावाच्च इति भावः। नाम सन्निपातपरिभाषा सत्यं, नाम क्वचिन्न प्रवर्तते क्वचित् प्रवर्तते, परन्तु यत्र न प्रवर्तते तत्र किमपि मानं भवति, प्रमाणं भवति। समीचीनम्। अतः सा परिभाषा नेत्रे निमील्य यत्र इच्छा भवति तत्र प्रवर्तयामः, यत्र इच्छा न भवति तत्र न प्रवर्तयामः इति तथा नास्ति। कष्टाय क्रमण इत्यादयः निर्देशाः वर्तन्ते, अतः रामाय इत्यादिषु तस्याः प्रवृत्तिः न भवति अनित्यत्वात्। एवमेव यत्र यत्र तस्याः प्रवृत्तिः न भवति तत्र तत्र अनित्यत्वज्ञापकं किमपि ऋषिवचनम् अस्माभिः आश्रीयते एव। अतिशिष्टप्रयोगः वा कश्चन, वस्तुतः शिष्टः इत्येव वक्तव्यः, अतिशिष्टः इति न वक्तव्यं। शिष्टप्रयोगः, यतः शिष्टे एव सः शिष्टः जातः एव अतः शिष्टः, यतः तस्मिन् सर्वापेक्षयापि अतिशयिता भवत्येव। अस्तु, तर्हि अथवा शिष्टप्रयोगः वा तथा स्यात् यस्य साधनाय सन्निपातपरिभाषायाः अनित्यत्वं वक्तव्यं, परन्तु प्रकृते सर्वत्रापि सन्निपातपरिभाषा अनित्यतां भजते। समीचीनम् इति एतादृश अर्थाश्रयणाय अथवा एतादृश अर्थाश्रयणे प्रमाणं यत्किमपि नास्ति, तत्र प्रमाणाभाव एव। अतः नेदं तत्र युज्यते इति कृत्वैव इदं निर्मूलम् इति। नाम केषाञ्चन एषा या अवधारणा वर्तते सा निर्मूला वर्तते, तत्र भाष्यप्रामाण्यम् अथवा ऋषिप्रामाण्यं यत्किञ्चिदपि नास्ति इति भावः। समीचीनम् इति खण्डनं विधाय ततः परम् अग्रे अत्र एतत् सम्बद्धान् एव कांश्चन विचारान् इतोपि उपस्थापयति ग्रन्थकारः। तत्र अग्रे या पङ्क्तिः अस्माभिः पठनीया वर्तते मूले, तस्याः पङ्क्तेः अवगमनाय अथवा तस्यां पङ्क्तौ प्रवेशाय तत्र अवतरणिकारूपेण व्याख्याता किञ्चित् कथयन्नस्ति। तद् वयम् आदौ अधुना पश्यामः। कथयति स्यादेतत्, इदं स्यात्, किं स्यात् अग्रे कथयति जरसौ जरसाम् इत्यत्र औङ् आपः ह्रस्वनद्यापो नुट् औङ् आपः इति सम्बन्धः तस्य
जरसौ इत्यत्र नाम द्विवचनसम्बन्धः भवति खलु, तेन शी इति क्रियते औ इत्यस्य स्थाने। ह्रस्वनद्यापः नुट्, ह्रस्वान्तात् नद्यन्तात् आबन्तात् च परतः आमः नुडागमः भवति इति तस्य अर्थः। समीचीनं कथयति इत्यपेक्षया परत्वात् अस्तु जरसादेशः। नाम तत्र परत्वात् जरसादेशः भवतु। अस्माभिः तु पूर्वं किम् उक्तं, तत्र क्वचित् अन्तरङ्गत्वात्, क्वचित् तत्र नाम नित्यत्वात् वा एते प्रवर्तन्ते एव। नाम शी इति आदेशः वा अपि च जरसादेशः वा आदौ एव प्रवर्तते इति बहवः। नैव, शी इति आदेशापेक्षया जरसादेशः आदौ एव प्रवर्तते। नुटः विधानानन्तरं जरसादेशः आदौ एव प्रवर्तते। वस्तुतः अष्टाध्याय्यां जरसादेशः पूर्वम् औङापः ह्रस्वनद्यापो नुट इति च सूत्रद्वयं परतः नाम पश्चाद् विद्यते इति भावः। ततः तत्र कथयति औङापः ह्रस्वनद्यापः नुट इत्यपेक्षया परत्वात् अस्तु जरसादेशः। नाम तत्र परत्वात् जरसादेशः भवतु, नाम एवं रीत्या कुर्मः। अग्रे कथयति अस्तु च ङेङसि ङस्सु, ङे अर्थात् चतुर्थी विभक्तिः, ङसि अर्थात् पञ्चमी विभक्तिः, ङस् अर्थात् षष्ठी विभक्तिः। जरसे जरसः इत्यत्र चतुर्थ्यां जरसे जरसः इति पञ्चम्यां षष्ठ्यां च इत्यत्र याटम् अन्तरङ्गत्वात् बाधित्वा जरसादेशः। एवं खलु, नाम प्रकृतेपि याटम् अन्तरङ्गत्वात् बाधित्वा जरसादेशः भवतु। एवं खलु, अस्तु च किमुक्तम्, अस्तु च ङेङसि ङस्सु जरसे जरसः इत्यत्र नाम इति प्रयोगद्वये याटम् अन्तरङ्गत्वात् बाधित्वा, नाम तत्र याटः बाधः खलु क्रियते, जरसादेशः नाम जरसादेशः एव भवति इति परत्वात्। सम्यक्, इदमेव खलु अस्माभिः कृतं वर्तते। पूर्वं यत् पठितं किं प्राक्तनपङ्क्तौ जरसौ जरसाम् इत्यत्र औङ आपः ह्रस्वनद्यापो नुट इत्यपेक्षया परत्वात् जरसादेशः अस्तु। सम्यक्, यत् एवमेव च कृतम् अस्माभिः। यतः अत एव तत्र जरसौ जरसाम् इत्यादीनि रूपाणि खलु साधितानि। अपि च अस्तु च ङेङसि ङस्सु जरसे जरसः इति याटमन्तरङ्गत्वात् बाधित्वा जरस्, अत्र अन्तरङ्गत्वात् अस्माभिः जरसादेशः कृतः। समीचीनम्। अतः तत्र औङापः इत्यनेन शी न भवति, ह्रस्वनद्यापो नुट् इत्यनेन नुड् न भवति। कुतः? यतोहि परत्वात् जरसादेशः प्रवर्तते इत्युक्तम्। एवं तृतीया विभक्तेः एकवचने तत्र नाम याडापः इत्यनेन याडागमः न भवति। कुतः? यतः अन्तरङ्गत्वात् जरसादेशः एव तत्र प्रवर्तते इत्युक्तं। नाम तदपि अस्तु, नाम यथा यथा कृतं तथैव भवतु, चिन्ता नास्ति। अग्रे कथयति अस्तु च ङौ जरसि, नाम अस्तु च ङौ नाम ङि प्रत्यये परतः जरसि इत्यत्र नाम सप्तमी विभक्तेः एकवचने इत्यत्र नित्यत्वात् आमम् अन्तरङ्गत्वात् याटञ्च बाधित्वा जरसादेशः इत्थमेव खलु पूर्वं कृतम् अस्माभिः। तत्र नित्यत्वात् अन्तरङ्गत्वात् याटं च बाधित्वा, नित्यत्वात् आमम् अन्तरङ्गत्वात् च याटम् अन्तरङ्गत्वात् याटं च बाधित्वा जरसादेशः सप्तमी विभक्तेः एकवचने जरसि इति खलु रूपं साधितं। जरसि सि इति ह्रस्व इकारः। सम्यक्, नाम यथा यथा भवद्भिः एतावता कृतं तथा तथा सर्वम् अस्तु भवतु इति। सम्यक्, परन्तु कथयति अग्रे तथापि तस्य जरसादेशस्य, नाम सः यः जरसादेशः वर्तते तस्य
स्थानिवत्वेन, एवं खलु, जरस् इति आदेशः कस्य स्थाने क्रियते? जरा इति शब्दस्य स्थाने क्रियते। सम्यक्। अतः कथयति स्थानिवत्वेन, नाम आदेशः स्थानिवद् भवति इति भावः। आदेशः कः? जरस्, स्थाने कः? जरा। स्थानिवत्वेन आवन्तत्वात्, नाम स्थानिधर्मः आदेशे आरोपितश्चेत् इदानीम् आदेशस्यापि आवन्तत्वं वर्तते। आवन्तत्वात् तदाश्रित्य, नाम आवन्तत्वम् आश्रित्य एत्व शिभाव याड् नुडागमाः कुतो न स्युः इति भावः। समीचीनं। तत्र एत्वं क्व इति चेत् तृतीया विभक्तेः एकवचने आङिचापः। अतः तेन प्रकृते एत्वं स्यात्। मानव शीभावः औ प्रत्यये परतः नैव औ इत्यस्य औ औट् इत्यनयोः स्थाने शी इति स्यात्। समीचीनम्। ए इति स्यात्, क्षन्तव्य इ इति स्यात्। याडनुडागमाः, तत्र याडापः इत्यनेन याडागमः अपि स्यात् यत्र यत्र तस्य अवसरः वर्तते। नुडागमः अपि च षष्ठी बहुवचने तत्र नुडागमः स्यात्, नाम जरसादेशः कृतश्चेदपि एते सर्वेपि अत्र प्राप्नुयुः। तदेव कथयति कुतो न स्युः, तेपि भवितुम् अर्हन्ति खलु। स्थानिवद्भावेन जरा इति आबन्तत्वधर्मः अस्माभिः तत्र जरसि इति आदेशे स्थानिवद्भावेन लभ्यते। अतः आवन्तत्वधर्मः जरसि इति सकारान्तस्यापि आदेशस्य सञ्जातः। तर्हि तदेव आङिचापः, औङ आपः, याडापः, ह्रस्वनद्यापो नुठु इत्येते सर्वेपि विधयः ततः परमपि प्रवर्तेयुः, प्रवर्तेरन्। तथा चेत् तर्हि पश्यन्तु, एत्वप्रसङ्गः क्व वर्तते? तृतीया एकवचने, एवं खलु। तर्हि तत्र अन्तिमस्य सकारस्य, नाम जरस् आ इत्यवस्थायाम् अन्तिमस्य सकारस्य स्थाने एकारः स्यात्। कुतः? यतः तस्मिन् आबन्तत्वं प्रविष्टं वर्तते, परन्तु अन्ते तु अस्ति सकारः। अतः जर से आ, सम्यक्, अयादेशः जरसय आ, जरसया इति अनिष्टं रूपं स्यात्। सम्यक्। शीभावः समीचीनं। शीभावः यदि कृतः ओ औ औट्, अर्थात् प्रथमाद्विवचने द्वितीयाद्विवचने च यदि शी इति आदेशः कृतः तदा जरस् इ, जरस इ, जरसी इति रूपं भवति। तन्न भवति, तन्निर्मूलमिति पूर्वमुक्तमेव खलु। परन्तु तथा स्यात्। अग्रे कथयति याडनुडागमाः, चतुर्थी विभक्ते एकवचने, नाम तत्र ङितः परतः वर्तन्ते, तत्र याडागमः स्यात्। यथा चतुर्थी विभक्तेः एकवचने जरस् इति जरसादेशानन्तरमपि ङे इत्यस्य याडागमः, या ए, वृद्धिः यै, जरस्यै इति रूपं चतुर्थी विभक्तेः एकवचने स्यात्, यत्तु अनिष्टं। नुडागमः षष्ठी विभक्तेः बहुवचने जरसादेशानन्तरमपि जरस आम् इत्यत्र जरसि, जरसि इति शब्दे स्थानिवद्भावेन आवन्तत्वम् आश्रित्य तत्र ह्रस्वनद्यापः नुट्, ह्रस्वनद्यापो नुट् इत्यनेन नुडागमः स्यात्। जरस् नाम् मेलनेन जर्स् नाम् इति अनिष्टं रूपं स्यात्। अतः एते कुतः न स्युः? यतोहि जरसादेशः स्थानिवद्भावं प्राप्नोति खलु। अतः आबन्तत्वधर्मः, स्थानिनीयः आबन्तत्वधर्मः वर्तते, सः आबन्तत्वधर्मः अस्मिन् जरसादेशे अपि प्रविष्टः स्यात्। ततः तस्य, नाम जरसि सति तस्मिन् आवन्तत्वधर्मं पुरस्कृत्य एते एत्वादयः प्रवर्तेरन्, ये तु अनिष्टाः वर्तन्ते। कथयति अग्रे, किञ्च अनेन एव न्यायेन, समीचीनं, नाम यथा
प्रकृते अनेन नाम स्थानिवद्भावन्यायेन नाम यथा स्थानिवद्भावेन अत्र एत्वादयः प्राप्यमाणाः वर्तन्ते तथैव कथयति नासिकाशब्दस्य निशाशब्दस्य पृतनाशब्दस्य च एत्वशिभावयाडनुडागमान् बाधित्वा समीचीनं पद्दन्नो मासरन्नषदन्यूषन्दोषण्ये कञ्चकन्नुदन्ना सञ्चस्पृतिषु इत्यादिना नस निश पृथ् इत्यादेशेषु क्रमेण कृतेषु तेषां स्थानिवद्भावेन आवन्तत्वमाश्रित्य एत्वशिभावयाडनुडागमाः प्रसज्येरन् इति समीचीनं नाम अत्र पश्यन्तु तत्र पद्दन्नो मासरन्नषदन् इत्यस्य कश्चन विषयः अस्माभिः पूर्वं पठितः कश्चन अग्रे पठनीयः वर्तते समीचीनं स्त्रीलिङ्ग तत्र विद्यमानाः स्त्रीलिङ्गशब्दाः अधुना अत्र स्त्रीलिङ्गप्रकरणे एव अस्माभिः तत्र चर्चयिष्यन्ते एवं खलु तर्हि तदेव उक्तं नाम नासिका निशा पृतना इति शब्दत्रयं वर्तते ततः नाम तेषां स्थाने निषादयः आदेशाः भवन्ति सम्यक् तर्हि नासिकाशब्दस्य स्थाने नस् इति आदेशः भवति निशा इत्यस्य स्थाने निश् इति आदेशः भवति पृतना इत्यस्य स्थाने पृथ् इति आदेशः भवति तर्हि आदेशः स्थानिवत् स्यात् एवं खलु एवं चेत् आदेशेषु स्थानिवद्भावः अत्र प्रवर्तेत तेन किं कथयति पङ्क्तेः आरम्भः पश्यन्तु किञ्च अनेनैव न्यायेन नासिकाशब्दस्य निशाशब्दस्य पृतनाशब्दस्य च एत्वशीभावयाडनुडागमान् बाधित्वा नाम एत्वविधिः यः वर्तते शीभावः विधिः यः वर्तते एत्वविधिः नाम आङिचापः शीभावः नाम औङ आपः याड्विधिः नाम याडापः नुड्विधिः नाम ह्रस्वनद्यापो नुटु सर्वत्र आप इति श्रूयते कथयति बाधित्वा पद्दन्नो मास इत्यादिना निस् निश् पृथ् इत्यादेशेषु निस् निश् इत्यादयः आदेशेषु कृतेषु क्रमेण कृतेषु तेषां क्रमेण नाम इति आदेशेषु क्रमेण कृतेषु तेषां स्थानिवद्भावेन आवन्तत्वमाश्रित्य नाम ते ये आदेशाः वर्तन्ते तेषाम् आवन्तत्वं स्यात् कथं स्यात् स्थानिवद्भावेन आश्रित्य आवन्तत्वं स्यात् कथयति तेन एत्वशीभावयाडनुडागमाः प्रसज्येरन् इति सम्यक् तर्हि तदेव तृतीयाविभक्तेः एकवचने नसा इति प्रयोगम् अपेक्षितं यदि तर्हि तत्र नस इत्यत्र सकारस्य स्थाने एत्वं स्यात् नसे नसया इति अनिष्टं रूपं स्यात् नि ए निश अस्ति खलु आदेशः तत्र आबन्तत्वम् अस्ति स्थानिवद्भावेन अतः नि ए ततः यण् स्यात् ञे तदनन्तरम् अयादेशः स्यात् ञयया इति अनिष्टं रूपं स्यात् निशा इति अपेक्षितं तृतीयायां निशादेशपक्षे एवमेव पृथ् इत्यत्रापि अनिष्टानि रूपाणि स्युः यदि एत्वादयः अत्र प्रवृत्ताः तर्हि सम्यक् इति शङ्कते नाम एवं कृत्वा तत्र शङ्कां करोति केन यद्यपि इत्यादिना मूले पश्यन्तु अतः यद्यपि इत्यतः आरभ्य वयम् अग्रिमे पाठे पठिष्यामः अद्य तावत् व्याख्यात्रा स्यादेतत् इत्यतः यदुक्तं अपि च यद्यपि इत्यतः पूर्वम् अस्माभिः व्याख्यायां याः अनापत्तयः पठिताः तासां किञ्चित् वयं सम्यक्तया बुद्धौ स्थापनं कुर्मः किम् इष्टम् अस्ति किम् अनिष्टम् अस्ति इति जानीमः ततः परम् अत्र अग्रिमसिद्धान्ते वयं प्रवृत्ताः भविष्यामः अद्यतनपाठः तावत् अत्रैव उपसंह्रियते अत्रैव मङ्गलं कुर्मः मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते एवञ्च अजन्तस्त्रीलिङ्गप्रकरणस्य अस्माकं क्रमे तत्र एषः
चतुर्थः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।